ಅಂಬಿಪೋಡೆ ಮತ್ತೆಲ್ಲ आराधयामि मणिसन्निधमात्मलिङ्गं मायापुरीं हृदयपङ्कजसन्निविष्टं श्रद्धानदिविमलचित्तजलाभिषेकै नित्यं समाधिकुसुमैः पुनर्भवाय रत्नैकल्पितमानसं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदामोदाङ्गितं चन्दनम् राधीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तदा दीपं देवदयानिधे पशुपदे कल्पितं गृह्यता सौवर्णेन वरत्नकण्ठरसिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोधनियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरगण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु चक्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणावेणिमृदङ्गगानकलागीतं च नृत्यं तदा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा केयत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां कृगाण प्रभो आत्मा त्वं गिरिजापदे सहचरा प्राणा शरीरं मृगं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः